सत्यं शौचं दया दानम् एकभक्तं तु भोजनं वर्षावधि श्रिया कार्यं तेन पुत्रेति निर्मलः एवमुक्त्वा ययो योगी विप्रस्तु गृहमागतः पत्न्या बाणो बलं तत्त्वा स्वयं यादासु कुत्रचित् तरुणी कुटिला तस्यै सख्याग्रे च रिरोधः अहो चिन्ता ममोत्पन्ना बलं चाहं न भक्षये बलभक्षण गर्भ स्यात् गर्भेणे उदरवृद्धिदा स्वल्पभक्षं तदो शक्ति गृहकार्यं कथं भवेद् दैवादाडीवदे ग्रामी फलयेद्गर्भिणी कलं शुभवत्निवासदे गर्भः तं कुक्षे कलम् उत्सृजेद् तिर्यक्चेद् आगतो गर्भा तदा मे मरणं भवेद् प्रसूदो दारुणा दुःखं सुकुमारी कथं सखे मन्दाया मयि सर्वस्वं ननन्दा संहरे तदा सत्यशौचादिनेमो दुराराध्ये सदृश्यते लालेन पालेन दुःखं प्रसूदाया च वर्तते वन्द्या वा विधवा नारी सुगिनी चेदि मे मदिः एवं कुदर्कयोगेन तद्बलं नैव भक्षितं पत्या पृष्टं बलं भुक्तं चेरित एरिदम् एकदा भगिनी तस्याः तद्गृहं सेचया आगता तदग्रे करिदं सर्वं चिन्तेयं महदीहि मे दुर्बला तेन दुःखेन हि अनुजे करवाणि किं सा ब्रवीन्मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं स गर्भे वे पुत्रा तिष्ठगृहे सुखं वित्तं तं मत्पदे यच्च सदे दास्यति बालकं षाण्मासिको मृदो बाला इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे बलमर्पयदेन्वै त्वं परिशातं तु साम्प्रतं तत्तत् आचारितं सर्वं तदेव श्रीस्वभावतः अधकालेन सा नारी प्रसूदा बालकं तदा आनीय जनगो बालं रहस्ये धुन्दुलीं ततो तया च कथितं पत्रे प्रसूदा सुखमर्भः लोकस्य सुख उत्पन्नम् आत्मदेव प्रचोदयात् ततो दानं द्विजादिभ्यो जातकर्म विधाय च ईदवात्रित्रहोषभूत् तद्वारे मङ्गलं बहु वर्तुरग्रे अब्रवीद्वाक्यं सैन्यं नास्ति कुजे मम अन्ये स्तनेन निर्दुक्ता कथं पुष्णामि बालकं मत्ससूच प्रसूताय मृदो बालस्तु वर्तते तमगार्य गृहे रक्ष सा देर्भं पोषयिष्यति पदिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य दुन्दुकारीति नाममात्रा प्रतिष्ठितं 3 मासे निर्गते चाद साधेनु सुषोर्भगं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारं स्वयम् आददे मत्वा आश्चर्यं जना सर्वे दृदृशार्थं समागतः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यता येन्यो बालप्रसूदास्तु देवरूपीति कौतुकं न ज्ञातं तत्प्रहस्यं तु केनोऽभिविधियो गतः गोकर्णं तं सुदं दृष्ट्वा गोकर्णं नाम चाकरोतु कियत्कालेन तौ जातो तरुणो तनयो उभो गोकर्णपण्डितो ज्ञानी दुन्दुकारी महाकलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता चाशवहस्तेन भोजनं चौरा सर्वजनद्वेषी परवेस्मा प्रदीपकः लालनयार्भाकं धृत्वा सद्यकूपे नृपादयद् हिंसिका सत्रधारी च दीनदानं च प्रपीडक चाण्डालबिरदो नित्यं पाशकर्ता सुसङ्गतः तेन वेश्याकुशङ्केन पित्रं वित्रं तु नाशितम् एकदा पितरो ताड्ये पात्राणि स्वयमाहरद्
तत्पिता कृपणा प्रोचेहि धनहीनोरुरोधः मन्दिरां तु समीचीनं कुपदो दुःखदायका को तिष्ठामि गच्छामि को मे दुःखं व्यभोगयेद् प्राणास्यजामि दुःखेन हा कष्टं मम संसिदं तदानीं तु समागत्ये गोकर्णज्ञानसंयुधः बोधयामास जनकं वैराग्यं परिदर्शयन् असार खलु संसारो दुःखरूपी विमोहः सुदकस्य धनङ्कस्य स्नेहवान् ज्वलते निशं नाचेन्द्रस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनैः कान्तजीवनः मुञ्जाज्ञानं प्रजारूपं मोहदे नरके गतिः निबदिष्यन्ति देहोऽयं सर्वत्यक्तावनं प्रजा तद्वाक्यं तु समाकर्ण्ये गन्तुकामा पिता अब्रवीत् किं कर्तव्यं वने ताद् तत्त्वं वद संविस्तरम् अन्धकूपे स्नेहपाशे बन्धे पङ्गुरहं षडा कर्मणा परितो नूनं मामुत्तर दयानिधे गोवर्णोवाच देहे स्थिमं सरुद्रे अभिमतिं त्यजत्वं जायासुरादिषु सदा ममतां विमुञ्च पश्यानि संजगरिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भवभक्तिनिष्ठाः धर्मं भजस सर्वं दजलोकधर्मान् सेवस्य साधुपुरुषान् जयि कामतृष्णाम् अन्यस्य दोषगुणाचिन्तनम् आशुमुक्ता सेवा कदारसमहो निधरां बिभत्वम् एवं सुरोक्तिवसतोऽपि गृहं विहाय यादो वनं शिरमदिः जलषष्टिवर्षः युक्तो हरे अनुदिनं परिचर्ययासो श्रीकृष्णमावनेरं दशमस्य पाडाद् एवं सुरोक्तिवसतोऽपि गृहं विहाय यादो वनं शिरमदि जलषष्टिवर्षः युक्तो हरे अनुदिनं परिचर्ययासो श्रीकृष्णमावनेरं दशमस्य पाडाद् श्रीहरे नमः। इति श्रीपद्मपुराणे उत्तरकाण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्रीहरे नमः। गोपिकाब्जीवनस्मरणं गोविन्द गोविन्द। जय सद्गुरुनाथ महाराज की।